तन्मे कथय षण्मुख। स्कन्द उवाच। शक्रशाकम्भरी देव्या कवचं सिद्धिदायकम् कथयामि महाभाग शृणु सर्वशुभावहम्। अस्य श्रीशाकम्भरी कवचस्य स्कन्दऋषिः शाकम्भरी देवता अनुष्टुप्छन्दः चतुर्विधपुरुषार्थसिद्ध्यर्थे जपे विनियोगः। ध्यानम् शूलं खड्गं च डमरुं दधानामभयप्रदम् सिंहासनस्थां ध्यायामि देवी शाकम्भरीमहम्। अथ कवचम्। शाकम्भरी शिरः पातु नेत्रे मे रक्तदन्तिका कर्णो रमे नन्दजः पातु नासिकां पातु पार्वती।